अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। यो नित्यमच्युतपदाम्बुजयुग्मरुग्मव्यामोहतस्तरितराणि तृणाय मेनेऽस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेषावद्यं वद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो नदजनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्योस्तदादिष्टेन वर्त्मना ब्रह्मसूत्र पदान्तस्थवेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे द्वितीयस्य अध्यायस्य अविरोधाध्यायस्य प्रथमस्य स्मृतिपादस्य अन्तिमम् अधिकरणं दशमम् अधिकरणं प्रयोजनवत्वाधिकरणम्। न प्रयोजनवत्वात् लोकवत्तु लीला कैवल्यम्। वैषम्यनैर्घ्रण्येन सापेक्षत्वात् तथा हि दर्शयति। न कर्माविभागादिचेन्नानादित्वादुपपद्यते चाप्युपलभ्यते च सर्वधर्मोपपत्तेश्च इति सूत्रपञ्चकात्मकम् इदं प्रयोजनवत्वाधिकरणं। तदादौ अस्य अधिकरणस्य पाठः ब्रह्मणो जगत्कारणत्वं सम्भवति न इति संशयः। न सम्भवति इति पूर्वः पक्षः बुद्धिपूर्वारम्भाणां सप्रयोजनत्वात् ईश्वरस्य च स्वत एव अवाप्तसमस्तकामस्य जगत्सृष्ट्यारम्भे प्रयोजनाभावात् गर्भवासादिदुःखरूपत्वात् सृष्टेः परानुग्रहेणापि न स प्रयोजनवत्वम् इति राद्धान्तस्तु। परिपूर्णस्यापि ईश्वरस्य केवल लीला प्रयोजनाय जगत्सृष्ट्याद्यारम्भः सम्भवति। यथा लोके सप्तद्वीपवर्तीं मेदिनीम् अधितिष्ठतः महाराजस्य परिपूर्णस्यापि केवल लीलैकफलाः कन्दुकाद्यारम्भाः दृश्यन्ते। तद्वदीश्वरस्यापि प्रयोजनाय जगत्सृष्ट्यारम्भः सम्भवति न प्रयोजनाय इति। सूत्रार्थस्तु न प्रयोजनवत्वात् सृष्टेः ईश्वरस्य स्वतः परिपूर्णस्य प्रयोजनाभावात् न स्रष्टृत्वम्। लोकवत्तु लीला कैवल्यम्। लीला कैवल्यं लीलायाः प्रयोजनत्वे कैवल्यं सम्भवति। केवलायाः लीलायाः सृष्ट्यारम्भप्रयोजनत्वं सम्भवति इत्यर्थः। लोकवत् यथा लोके राजा राज्ञः कन्दुकाद्यारम्भे देवमनुष्यादि विषमसृष्ट्या पक्षपातप्रसंगात्
दुर्विषः दुःखगर्भत्वेन नैर्घण्यप्रसङ्गाच्च परमकारुणिकस्य परमपुरुषस्य परिपूर्णस्य लीलार्थमपि जगत्सर्गः न सम्भवतीत्याशङ्क्याः वैषम्यनैर्घण्ये न सापेक्षत्वात् तथा हि दर्शयति। ईश्वरस्य विचित्रजगत्सृष्टौ देवादिवैषम्यप्रयुक्तपक्षपातः दुःखप्रदजगत्सर्गे नैर्घण्ये च न सम्भवति। येषामपि ईश्वरस्य क्षेत्रज्ञकर्मसाक्षित्वात् वैषम्यादौ ईश्वरस्य क्षेत्रज्ञकर्मसापेक्षत्वात् क्षेत्रज्ञानां पूर्वपूर्वकर्मपर्यालोच्य तत्तत्कर्मानुगुणं विषमं जगत् सृजतीति तत्तत्कर्मैव वैषम्यादिहेतुरित्यर्थः। तथा देवादिदेहयोगं क्षेत्रज्ञानां तत्तत्कर्मसापेक्षं दर्शयति हि श्रुतिः साधुकरी साधुर्भवति पापकरी पापो भवति इति। न कर्माविभागादिति चेन्नानादित्वादुपपद्यते चाप्युपलभ्यते च। सृष्टेः प्राक् कर्म न विद्यते क्षेत्रज्ञाभावात् तदभावश्च सदैव सौम्येदमग्रासीत् इति अवधारणावगतात् अविभागात् इति चेत् तन्न अनादित्वात् क्षेत्रज्ञानां तत्तत्कर्म प्रवाहाणां क्षेत्रज्ञानां तत्तत्कर्म प्रवाहाणाञ्च उपपद्यते च क्षेत्रज्ञस्वरूप अनादित्वेपि नामरूपविभागाभावात् अविभागश्रुतिः। अन्यथा अकृताभ्यागम कृतविप्रणाशप्रसङ्गात् उपलभ्यते च श्रुतिस्मृत्योः क्षेत्रज्ञानाम् अनादित्वं तद्धेदं तर्हि अव्याकृतमासीन्नामरूपाभ्यां व्याक्रियते इति नामरूपव्याकरणमात्रश्रवणात् क्षेत्रज्ञानां स्वरूपानादित्वं सिद्धम्। ज्ञाज्ञौ द्वावजावीशनीशौ नित्यो नित्यानां चेतनश्चेतनानां प्रकृतिं पुरुषं चैव विध्यनादि उभावपि इति अविभागश्रुतिरपि नामरूपविभागाभावादेव उपपद्यते इत्यभिप्रायः। अत्र पाठान्तरम् सृष्टेः पाक्कर्म न विद्यते क्षेत्रज्ञाभावात्। सृष्टेः प्राक् कर्म न विद्यते क्षेत्रज्ञाभावात् तदभावश्च सदैव सौम्येदम् इत्यादौ इत्यवगत अवधारणावगतात् अविभागात् इति चेत् तन्न अनादित्वात् क्षेत्रज्ञानां तत्तत्कर्म प्रवाहाणाञ्च तद्धेदं तर्हि अव्याकृतमासीत् तन्नामरूपाभ्यां व्याक्रियता इति व्याकरणमात्रश्रवणात् क्षेत्रज्ञानां स्वरूपानादित्वं सिद्धम्। उपपद्यते क्षेत्रज्ञस्वरूपानादित्वेपि नामरूपविभागाभावाद् विभागश्रुतिः। अन्यथा अकृताभ्यागम कृतविप्रणाशप्रसङ्गात् उपलभ्यते च श्रुतिस्मृत्योः क्षेत्रज्ञानामनादित्वं ज्ञाज्ञौ द्वावजावीशनीशौ नित्यो नित्यानां चेतनश्चेतनानां प्रकृतिं पुरुषं चैव विध्यनादि उभावपि। न जायते इत्यादिभिः सर्वधर्मोपपत्तेश्च
प्रधान परमाण्वादिषु अनुपपन्नानां स्वपक्षदोषात् इत्यादिषु उक्तानां सर्वेषां धर्माणां कारणत्वोपपादकानां ब्रह्मणि उपपत्तेश्च ब्रह्मैव कारणम् प्रधानपरमाण्वादीनां परिमितशक्तिकत्वात् लोकदृष्टवस्तुसजातीयत्वाच्च अनुपपत्तयः सहस्रशः सन्ति ब्रह्मणः शास्त्रैकसमधिगम्यतया सकलेतरविसजातीयत्वेन अचिन्त्यशक्तित्वात् सर्वशक्तित्वश्रुतेश्च सर्वम् उपपन्नम् इत्यर्थः इति प्रयोजनवत्वाधिकरणम्। परमपुरुषः यद्यपि अवाप्तसमस्तकामः किमपि तेन प्राप्तव्यं नास्ति तथापि लीलार्थं जगत् सृजति इति जगत्सृष्टिः लीलार्था इति अस्मिन् अधिकरणे संसाध्य उपपाद्यते। लीलया सृजति इति तु वयं बहुत्र शृणुमः, परन्तु अत्र आक्षेपः कः इति चेत् परमपुरुषः अवाप्तसमस्तकामः नाम लोके ये ये कामाः वर्तन्ते इच्छाः वर्तन्ते ताः सर्वाः अपि इच्छाः स्वेन परिपूरिताः प्राप्ताः इत्यर्थः। कामः अवाप्तः येन सः अवाप्तकामः अवाप्तः कामः इच्छा इष्टं यद्यत् तत्सर्वं प्राप्तम्। यदि सर्वं प्राप्तं तर्हि कस्मै प्रयोजनाय जगत् सृजति? प्रयोजनमनुद्दिश्य न मन्दोऽपि प्रवर्तते। किमपि प्रयोजनाभावात् अयं तु कर्ता न भवितुमर्हति इति पुनरपि प्रबलः आक्षेपः। यद्यपि स्वयं च प्रतिज्ञां करोति अहमेव बहु भवेयमिति बहु भवत्यपि इत्यादिकं च वदन्ति, परन्तु इदानीं कर्ता कः? ईश्वरः, परमात्मा परं ब्रह्म नारायणः। तर्हि सः किमपि प्रयोजनाय खलु जगत्सृष्टिं कुर्यात्। यथा अहं धनकनकादिकामनया एव उद्योगादिकं करोमि, तदर्थं किमपि कंपनी इत्यादिकम् उद्घाट्य तस्मात् वस्तूनाम् उत्पादनादिकमपि करोमि। धनकनकादि अवाप्ति कामना एव नास्ति चेत् किमर्थं करोमि? न प्रवृत्तो भवामि। एवं भगवता किमपि प्राप्तव्यमेव नास्ति, अतः तदीयं तत्कर्तृकं सर्जनकार्यं किं प्रयोजनकं? यत् किमपि न प्रयोजनमेव नास्ति, अतः अत्र परं ब्रह्म नारायणः कर्ता न भवितुमर्हति इति अत्र आक्षेपः। तत्कृते मूल सिद्धान्तानुगुणं समाधानञ्च। ब्रह्मणो जगत्कारणत्वं संभवति न इति संशयः। संभवति अथवा न संभवति इति संशयः। न संभवति इति पूर्वः पक्षः। पूर्वपक्षिणां का युक्तिः? यत् आरम्भः एव सृष्टिः, सर्जनम् आरम्भः किमपि प्रयोजनाय एव भवति।
प्रयोजनमनुद्दिश्य तु न भवति। आरम्भं करोति इति चेत् बुद्धिपूर्वा सृष्टिः। आरम्भणम् इत्याकारकं बुद्धिपूर्वकमपि वर्तते। अत्र भगवान् इच्छति कामयते बहु भवति इति खलु वदति श्रुतिः। अतः बुद्धिपूर्व आरम्भः इति भवति चेत् तत्र किमपि प्रयोजनमेव स्यात्। अत्र तु प्रयोजनं निषिद्धम्। अतः स्पष्टयति बुद्धिपूर्व आरम्भाणां सप्रयोजनत्वात् एतस्य ईश्वरस्य च स्वत एव अवाप्त समस्तकामस्य। ईश्वरः तु नारायणः, सः स्वत एव अवाप्त समस्तकामः। अतः जगत् सृष्ट्यारम्भे किमपि प्रयोजनमेव नास्ति। प्रयोजनाभावे किमर्थं प्रवृत्तो भवति? न केवलं तावदेव, प्रयोजनमपि नास्ति, दुष्प्रयोजनं वर्तते। यतोहि एतेषां जीवानां कृते गर्भवासादि दुःखम् अनुभावयति परमपुरुषः। तो गर्भवासादि दुःखमिति चेत् दुःखमेव भूत्, सुखमपि न। अतः स्वस्मै अपि किमपि प्रयोजनं नास्ति। यमुद्दिश्य सर्जनं करोति तत्कृतेपि किमपि प्रयोजनं नास्ति। यतोहि सः सुखापेक्षया दुःखमेव अनुभवति। अतः स्पष्टयति अवाप्त समस्तकामस्य जगत् सृष्ट्यारम्भे प्रयोजनाभावात्। प्रयोजनमेव नास्ति। किमर्थं कर्तव्यं? परानुग्रहेणापि न प्रयोजनवत्वम्। अन्यस्मै अनुग्रहो भवति, जीवस्य कृते कल्याणं भवति, अतः सर्जनमिति चेत् तत्कृतेपि कल्याणं नास्ति, तत्कृतेपि अमङ्गलमेव, दुःखमेव। गर्भवासादि दुःखं खलु तत्। यत्र क्वापि सुखमिव भाति, परन्तु तत् सुखमपि दुःखमूलं दुःखान्तं वा अथवा दुःखमध्यं वा भवत्येव। अतः प्रयोजनाभावात् परब्रह्म पुनः जगत्कारणं न भवति इति प्रबले आक्षेपे प्राप्तेराद्धान्तस्तु न प्रयोजनवत्वात्। एवं तु नास्ति, प्रयोजनं वर्तते। अतः जगत्सृष्ट्यारम्भे ब्रह्मणः कारणत्वं वर्तते। परिपूर्णस्य ईश्वरस्य, परिपूर्णस्यापि ईश्वरस्य, सः परिपूर्णः, पूर्णः परिपूर्णः, अवाप्त समस्तकामः इत्यर्थः। पूर्णस्यापि ब्रह्मणः ईश्वरस्य केवल लीला प्रयोजनाय जगत्सृष्ट्यारम्भः। प्रयोजनाभावात् परं ब्रह्म कारणं न भवति इति यः आक्षेपः आसीत्, तदाक्षेपस्य कृते एव साक्षात् प्रत्युक्तिः। ईश्वरस्य वशतो जगत्सृष्ट्यारम्भः केवल लीला प्रयोजनाय सम्भवति। प्रयोजनस्य विद्यमानत्वात् न ब्रह्म कारणं न इत्येतत् नाम ब्रह्म कारणम् इत्यर्थः। यथा लोके सप्तद्वीपवतीं मेदिनीं अधितिष्ठतः महाराजस्य परिपूर्णस्यापि केवल लीलैकफलाः कन्दुकाद्यारम्भाः दृश्यन्ते। कथम् इति चेत् एकः राजा नास्ति, महाराजा, चक्रवर्ती, सम्राट्। सः सम्पूर्णां पृथिवीं स्वहस्ते स्थापयति।
नाम सप्तद्वीपवती पृथिवी इत्यर्थः। संपूर्णरूपेण सप्तद्वीपवतीम् इमां पृथिवीमेव स्वायत्तीकृतवान्। अन्यत् किमपि शिष्टमेव नास्ति, अत्र सर्वम् अनुभूतम्। तत्तादृशस्य महाराजस्य कृते कन्दुकक्रीडा भवति चेत् किमपि प्रयोजनाय भवति वा? न किमपि प्रयोजनं। तदेव अन्ये रणजी ट्रोफी इत्यादिकं क्रीडन्ति, तेषां कृते तु प्रयोजनं वर्तते। धनकनकादीनाम् अर्जनं, राष्ट्रस्य कीर्तिवर्धनं, स्वपक्षस्य उद्गारः यथा भवेत्, उन्नतशिखरे स्थितिः एतेषां यथा भवेत् तथा कर्तुं प्रयासः भवति। अतः अत्रापि परमपुरुषः सर्वम् अवाप्तवान्, तथापि लीलया करोति, क्रीडया करोति। क्रीडया किं भवति चेत् आनन्दः भवति। अतः अस्मत्कृते तु एकः सदवकाशः उपलब्धः भवति। यदा प्रपञ्चरूपेण अस्मान् सृजति, वयमपि कर्मादिकं कुर्मः, तदानीं तु अस्माकं सर्जनं यद्वर्तते तदपि एतत् प्रयोजनवदेव भवति। अतः स्पष्टयति। मेदिनीम् अधितिष्ठतः महाराजस्य परिपूर्णस्यापि केवललीलैकरसफलाः कन्दुकाद्यारम्भाः। तद्वत् ईश्वरस्यापि प्रयोजनाय जगत्सृष्ट्यारम्भः सम्भवति। ईश्वरस्यापि प्रयोजनाय एव जगत्सृष्ट्यारम्भः। किं प्रयोजनमिति चेत् लीला एव प्रयोजनम्, आनन्दः एव प्रयोजनम्। यथा महाराजस्य कन्दुकक्रीडा तथा। सूत्रार्थस्तु न प्रयोजनवत्वात् प्रयोजनवत्वात् सृष्टेः ईश्वरस्य स्वतः परिपूर्णस्य प्रयोजन अभावात् न सृष्टत्वम्। प्रयोजनवत्वात् सृष्टेः न प्रयोजनवत्वात् इति आक्षेपः आसीत्। सृष्टेः प्रयोजनवत्वात् इति सिद्धान्तः, प्रयोजनस्य विद्यमानत्वात्, लीलारूपस्य प्रयोजनस्य। यद्यपि परमात्मा परिपूर्णः तथापि लीला प्रयोजनवत् प्रयोजनार्थं तां क्रीडाम् अनुतिष्ठति। प्रयोजनाय स्वतः परिपूर्णस्य प्रयोजनाभावात् न सृष्टत्वं नास्ति इति पूर्वपक्षः। पूर्वपक्षानुगुणत्वेन रूपेण सूत्रार्थः। सिद्धान्तस्तु आम् इति वदन्ति। लोकवत्तु लीला कैवल्यम्, लीला कैवल्यं लीलायाः प्रयोजनत्वे कैवल्यं सम्भवति। लीलायाः प्रयोजनत्वे, लीला एव प्रयोजनम्, आनन्दः एव, क्रीडा एव प्रयोजनम्। तदानीं लीला यद्वर्तते आनन्दः तत् सप्रयोजनं भवति। यदा सप्रयोजनं तेन किं प्रयोजनं भवति इति चेत् कैवल्यं प्राप्यते, मुक्तिः प्राप्यते इत्यर्थः। केवलायाः लीलायाः सृष्ट्यारम्भप्रयोजनत्वं सम्भवति इत्यर्थः। लीलापि एकं प्रयोजनमेव। लीला तु
प्रयोजनहीनं कार्यं नास्ति। किं प्रयोजनं तस्मात् भवति चेत् केषाञ्चित् कृते आनन्दो लभ्यते, केषाञ्चित् कृते अन्यान्यरीत्या प्रयोजनादिकं भवत्येव। परमपुरुषस्य कृते तु तस्मात् किमपि प्रयोजनं नास्ति। कुतः? सावाप्तकामः। कथं निर्यते? लोकवत्। यथा लोके भवति तथा। कुत्र अस्ति? लोकवत् यथा लोके राज्ञः कन्दुकाद्यारम्भे देवमनुष्यादि विषमसृष्ट्या पक्षपातात् पक्षपातप्रसङ्गात् दुर्विषः वो एतदेव पूर्णं भवति। लोकवत् यथा लोके राज्ञः कन्दुकाद्यारम्भे राज्ञः कन्दुकादिक्रीडायां किमपि प्रयोजनं नास्ति। कुतः? सः अपि अवाप्तकामः। यत् प्राप्तव्यं तत् तेन प्राप्तम्। अतः स्पष्टयति राज्ञः कन्दुकाद्यारम्भे लोकवत् इत्यर्थः। तस्य प्रयोजनत्वं वर्तते इत्यर्थः। कैवल्यरूपप्रयोजनं मोक्षरूपप्रयोजनं भगवत् साक्षात्कारस्य यथा वर्तते तत्तादृशकैवल्यरूपं प्रयोजनम् एतस्य कृतेपि अस्त्येव। अतः परमपुरुषः परमात्मा जगत्सृष्टा भवत्येव। तदग्रेपि पुनः आक्षेपः। यदि परमपुरुषः लीलया जगत् सृजति प्रयोजनं च वर्तते कैवल्यम् इत्येवं रूपेण उच्यते, तर्हि यः सर्जनं करोति कर्ता तस्मिन् विषमता वर्तते, नैर्घण्यं वर्तते इति सिद्धं भवति। स्वयमेव बहु भवति, स्वयमेव सर्जनं करोति, तदानीं सृष्टौ विषमता क्रियते। सृष्टौ देवमनुष्यादि सृष्टौ विषमता। तद् विषमता कथं तद्दर्शयति। देवमनुष्यादि विषमसृष्ट्याः पक्षपातप्रसङ्गात् एकं जीवं देवरूपेण सृजति, अपरं जीवं वायुरूपेण सृजति, अन्यं जीवम् इन्द्ररूपेण सृजति, अन्यं जीवम् अन्यान्यरूपेण सृष्ट्वा अस्मत्सदृशान् मनुष्यान् अपि सृजति। देवमनुष्यादि विषमसृष्ट्या विषमसृष्टिः भवति चेत् तदानीं पक्षपातः अभवत्। मत्कृते एतादृशमेव जन्म किमर्थं, भवत्कृते तादृशमेव जन्म किमर्थम्, अन्यस्य कृते एवं रूपेण इति किम्? भगवान् समानरूपेण सृजति, विषमसृष्टिं करोति इत्यर्थः। विषमसृष्टिं करोति इति चेत् तदानीं पक्षपातः। एकस्मिन् पक्षे एव पतितः सन् कार्यं करोति, अन्यपक्षं न पश्यत्येव। दुर्विषः दुःखगर्भत्वेन निर्घृणतापि दयापि नास्ति। रौरवादि नरकादिकमपि यच्छति, सोढुं न शक्यते। तत्तादृशगर्भवासादिकम् अनेन जीवेन कर्तव्यम्। गजादिगर्भवासः इतोपि अधिकादधिकं दिनादिकं गजगर्भः इत्येव खलु वदन्ति।
अतः परमपुरुषस्य समस्तकल्याणगुणाकरस्य अखिलहेयप्रत्यनीकस्य तस्य परमपुरुषस्य कृते दोषप्रसङ्गः निर्घृणता दोषः निर्दयता विषमता दोषः पश्यन्तु देवादिमनुष्यप्रयुक्त पक्षपातः दुःखप्रदजगत्सर्गे नैर्घृण्यं निर्घृणता दुःखप्रदजगत्सर्गे नैर्घृण्यञ्च न सम्भवतः वैषम्यादौ क्षेत्रज्ञस्य क्षेत्रज्ञकर्मसापेक्षत्वात् आशंका वर्तते नैर्घृण्यप्रसङ्गाच्च परमकारुण्य नैर्घृण्यञ्च न सम्भवति यदि सः परमपुरुषः पूर्वमाक्षेपः परमपुरुषस्य परिपूर्णस्य लीलार्थमपि जगत्सर्गः न सम्भवति अतः विषमता अस्ति निर्घृणता वर्तते अतः परमपुरुषस्य परब्रह्मणः परस्तात् एतत् जगत् इत्याकारकं लीलार्थमपि न सृष्टं भवितुमर्हति अतः अयं परमपुरुषः जगत्कारणं न इत्यत्र तात्पर्यम् अस्ति इति सिद्धान्तः क्यों वैषम्य नैर्घृण्ये न अतः विषमतापि नास्ति निर्घृणतापि परमपुरुषे न भवितुमर्हति प्रयोजनमस्ति वैषम्यनैर्घृण्यादिकं नास्ति वै प्रयोजनं वर्तते लीलार्थं करोति एवञ्च एतेषां जीवानां कृते उत्तरोत्तर अभिवृद्ध्यर्थम् एतादृशं सर्जनं करोति परमपुरुषः तत् प्रयोजनं लीलया एव करोति अतः लीला एव प्रयोजनं लीलारूपप्रयोजनमपि अस्ति एवञ्च विषमता नास्ति निर्घृणता नास्ति कुतः सृष्टिं परमपुरुषः विषमरूपेण किमर्थं करोति इति चेत् अस्माकं प्रारब्धकर्माद्याधारेण सृष्टिं करोति अतः तत्तौ सृष्टौ विषमता परमपुरुषे नास्ति निर्दयतापि नास्ति यस्य जीवस्य कृते यः योनिविशेषः इति सिद्धः तमेव योनिविशेषं एषः अनुगृह्णाति तेन सहैव तस्मिन्नेव देहे सोऽपि अन्तर्यामिरूपेण प्रविश्य एतं नयति अग्रे नयति इत्यर्थः निर्घृणता तु सर्वथा न भवत्येव स्पष्टयति वैषम्यादौ ईश्वरस्य क्षेत्रज्ञकर्मसापेक्षत्वात् क्षेत्रज्ञस्य जीवस्य कर्म यद्वर्तते तदपेक्ष्यैव ईश्वरः तस्य सर्जनादिकं करोति तदीय कर्म फलादिकं यच्छति इत्यर्थः क्षेत्रज्ञानां पूर्व कर्म पर्यालोच्य तत्कर्मानुगुणं विषमं जगत् सृजति यशः परमपुरुषः क्षेत्रज्ञानां पूर्व कर्म यद्वर्तते तत्पूर्वं चेत् कस्मादारभ्य अनादिकालप्रवृत्तम् इत्यर्थः तत्सर्वमपि पर्यालोच्य तदीय संपूर्ण कर्मानुगुणत्वेन रूपेण तत्कृते या सृष्टिः देया तामेव सर्जनं येषः अनुगृह्णाति परन्तु कुत्रापि टेन्शन् नास्ति
कुत्रापि क्लेशः नास्ति सर्जने लीला आनन्दः अतः आनन्दस्य प्रयोजनत्वात् प्रयोजनवत्वमपि अस्ति विषमतापि नास्ति निर्घणतापि नास्ति अतः परं ब्रह्म जगत् सृष्टौ कारणं भवति इत्यर्थः तत्कर्मैव वैषम्यादि हेतुः वैषम्ये नैर्घण्येत हेतुः तत्कर्मैव तथा देवादिदेहयोगं क्षेत्रज्ञानां च तत्कर्म सापेक्षं दर्शयति हि श्रुतिः देवादिदेहयोगे क्षेत्रज्ञानां कृते तत्कर्मैव साधनं भवति इति श्रुतिरेव दर्शयति अन्यथा श्रुतिः तद् न कथयेत् परन्तु स्पष्टरूपेण कथयति साधुकरी साधुर्भवति पापकरी पापी भवति यः साधुकर्म करोति सः साधुरेव भवति नाम योग्यः भवति इत्यर्थः यः पापकर्म करोति सः पापमेव भुङ्क्ते तत् पापस्य पुण्यस्य वा फलं कः प्रयच्छति चेत् यः अनुष्ठाता सः आचार्यः यः सः इत्यर्थः वैषम्यादिहेतुः तत्तत्कर्मैव तथा देवादिदेहयोगं क्षेत्रज्ञानां तत्तत्कर्म सापेक्षम् देवदेहादियोगं देवतिर्यं मनुष्यस्थावररूपेण योऽयं देहयोगः वर्तते सम्बन्धः वर्तते सः किमाधारितः इति चेत् तद्दर्शयति क्षेत्रज्ञानां तत्तत्कर्मसापेक्षं तेषां यत् प्रारब्धं कर्म वर्तते तदनुगुणत्वेन रूपेणैव सर्जनम् तथा देवादिदेहयोगं क्षेत्रज्ञानां तत्तत्कर्म सापेक्षं दर्शयति हि श्रुतिः तद्दर्शयति श्रुतिः किमिति साधुकरी साधुर्भवति पापकारी पापो पापी भवति अथवा पापो भवति अतः देवतिर्यं मनुष्यस्थावरे रूपेण सर्जनं परमात्मा आगत्य आटोमेटिक् करोति इत्येवं रूपेणापि नास्ति तन्त्ररूपेणापि न करोति तत्तत् कर्माधारेणैव करोति पश्यन्तु क्षेत्रज्ञानां तत्कर्मसापेक्षं दर्शयति श्रुतिः साधुकरी साधुर्भवति पापकरी पापो भवति पापकरी पापी भवति इत्यपि नोक्तं पापो भवति इति उक्तं पापं करोति चेत् सः पापस्वरूपः एव भवति अतः तदनुगुणत्वेन रूपेणैव विषमसृष्टिः तदनुगुणत्वेन रूपेणैव निर्घणतापि इत्यर्थः न कर्मा विभागादिति चेन्न अनादित्वादुपपद्यते चाप्युपलभ्यते च अस्तु सृष्टेः प्राक् कर्म न विद्यते क्षेत्रज्ञाभावात् सृष्टिः सृष्टेः प्राक् तु कर्म नास्ति खलु न कर्म कर्मैव नास्ति सृष्टि अनन्तरमेव खलु कर्म अतः सृष्टिरेव नाभूत् चेत् तदानीं तु कर्म नासीत्
वैषम्यं भवत्येव। वैषम्यं न भवेत् तदानीं विषमता न भवेत्, समता एव भवेत् इति आक्षेपस्य कृते आक्षेपस्य अभिप्रायः। कर्म न वैज्ञते कुतः क्षेत्रज्ञाभावात्, तदभावश्च कथमुच्यते? सृष्टेः प्राक् कर्म नासीत् इति कथमुच्यते इति चेत् सदैव सौम्यमग्र आसीत् इति वदति। सदैव सच्छाब्दवाच्यमेव तदेव एकमेव आसीत् इति वदन्ति। एकमेव आसीत् चेत् कर्मापि नास्ति। कर्मापि नास्ति, एकमेव खलु। कर्मापि नासीत्। तदपि किं वदन्ति? सजातीय विजातीय द्वितीय रहितं तत् एकम् इति खलु वदन्ति। अतः एकमेव आसीत् इति विद्यमानत्वात् तत् कर्मापि पूर्वं नासीत् इत्यर्थः। तदभावश्च सदैव सौम्येदमग्र आसीत् इति अवधारणावगतात् अविभागात्। अविभागात् अवधारण अवगमात् कुत्र अस्ति इति अवधारण अवगतात् अविभाग नाम सदैव सौम्येदमग्र आसीत् एकमेव एव इति अवधारणमस्ति खलु। अवधारण अवगतम् अविभागं तद्विना अन्यत् किमपि न। विभक्तनामरूप सहितं तत् एकमेव इति भवति। अवधारणात् न विभागः अविभागः अविभागः अवगतः इति चेत् तन्न अनादित्वात् उपपद्यते चाप्युपलभ्यते च। क्षेत्रज्ञानां तत्तत्कर्म प्रवाहाणां च अनादित्वात्। क्षेत्रज्ञः सृष्टेः प्राक् नासीत् इति उच्यते खलु, तन्न शक्यते। सृष्टेः प्रागपि आसीत्, सृष्ट्यवसरेपि वर्तते, सृष्ट्यनन्तरमपि भवत्येव। कथमिति चेत् सः अपि अनादिः, प्रकृतिरपि अनादि। अत एव अनाद्यनन्त जन्म साहस्य संबंधात् तदीयं कर्म अपि अनादि। मायापि अनादि, प्रकृतिरपि अनादि, जीवः अपि अनादि। तो एकमेव इत्यस्ति खलु चेत् एकमेव इत्यस्ति, तद् एकमेव विशिष्टम् एकमेव इत्यर्थः। एतादृशम् एकमेव। एतादृशम् एतद्विशिष्टम् एकमेव इत्यर्थः। अवधारण अविभागादि चेत् न तन्न अनादित्वात् क्षेत्रज्ञानां तत्तत्कर्म प्रवाहाणां च अनादित्वात् तदपि विद्यते एव पूर्वमपि। सृष्टेः प्राक् कर्म नासीत् इति वक्तुं न शक्यते। कर्मापि आसीत्, जीवोऽपि आसीत्। उपपद्यते च क्षेत्रज्ञस्वरूप अनादित्वेपि नामरूपविभागाभावात् अविभागश्रुतिः। क्षेत्रज्ञस्वरूप अनादित्वेपि, क्षेत्रज्ञम् अनादिरूपेण तत्र वर्तते एव, तथापि तत्कृते नामरूपविभागः नास्ति, अतः सूक्ष्मरूपेण भवति। तदानीं तत्र नामरूपविभागाभावात् अविभागश्रुतिः एकमेव वर्तते इत्येवं रूपेण तदानीं व्यवहारः इत्यर्थः। अतः उपपद्यते च क्षेत्रज्ञस्वरूप अनादित्वेपि अन्यथा क्षेत्रज्ञस्वरूप अनादित्वेपि नामरूपविभागाभावात् अविभागः। अन्यथा कृतविप्रणाशप्रसङ्गात्
अन्यथा किं भवति कर्माधारेण सृष्टिः न इति भवति चेत् तदानीं सर्वं समानरूपेण कृतस्य कृतेपि किमपि प्रायश्चित्तं नास्ति येन न कृतं किमपि तत्कृतेपि एतद्रूपेण इव सृष्टिः समानरूपेण अतः येन कृतं तत्कृते उत्कृष्टस्थानम् इत्यपि न समानरूपेण भवति चेत् सोऽपि अपकृष्टः भवति येन किमपि न कृतं सः अपि एतत् समः अभवत् अतः कृतस्य कृते किमपि प्रयोजनं नास्ति अकृतस्य कृतेपि किमपि तत्र अवनतिः नास्ति अकृत अभ्यागम कृत प्रणाशसम्भवात् कृतं तु नष्टं भवति अकृतं तु आयाति अकृत अभ्यागमम् वही बोलते उपलभ्यते च श्रुतिस्मृत्योः क्षेत्रज्ञानामनादित्वं क्षेत्रज्ञः अपि अनादिः प्रकृतिः माया अपि अनादिः इति कथमुच्यते चेत् तत्तु प्रमाणं श्रुतिरेव श्रुति एवं च स्मृति उभयमपि कुत्र उच्यते तद्धेदं तर्हि अव्याकृतमासीत् तन्नामरूपाभ्यां व्याक्रियते तद्धि इदं श्रुतियौ स्मृतेपि तद्धि इदं तर्हि अव्याकृतमासीत् वाक्यमेव पश्यन्तु अव्याकृतमासीत् व्याकृतं नासीत् नामरूप विभाग अनर्हावस्थायाम् आसीत् एकमेव आसीत् अव्याकृतमासीत् स्पष्टरूपेण वाक्यम् इदं व्याक्रियते हाँ अव्याकृतमासीत् तत् नामरूपाभ्यां व्याक्रियत स कः सृष्टिकर्ता परमपुरुषः नाम्ना रूपेण च तं विभक्तमकरोत् विस्तृतमकरोत् इत्यर्थः इति नामरूपविभाव्याकरणमात्रश्रवणात् क्षेत्रज्ञानां स्वरूप अनादित्वं सिद्धं नामरूप विभागः एव भवति अतः क्षेत्रज्ञः इत्याकारकः अनादिरेव भवति सिद्धः एव भवति जीवः अनादिः यथा परमपुरुषः अनादिः तथा मायापि अनादिः यथा परमपुरुषः तथा क्षेत्रज्ञस्य स्वरूपस्य अनादित्वं सिद्धं तस्य कर्मणः अनादित्वं कथं सिद्ध्यते कर्म इति चेत् माया प्रकृतिः तदपि पूर्वं नामरूपविभाग अनर्हमेव आसीत् तत्कृतेपि नामरूपविभागः दीयते अतः प्रकृतिरेव विस्तारं प्राप्नोति नाम जडविस्तारः स वृक्ष तरु गुल्म नदी पर्वतादिरूपेण पाषाणादिरूपेण तृणपुञ्जादिरूपेण अन्यान्यवस्तुरूपेण स्वरूपानादित्वं सिद्धं स्वरूपेण तद् उभयमपि अनादि परं ब्रह्मापि अनादि जीवोपि अनादिः जीवः अपि नित्यः ज्ञाज्ञौ द्वावजौ द्वौपि अजौ ईशनीशौ एका ईशः परः अनीशः जीवपरमात्मानौ सा नित्यः नित्यानां चेतनश्चेतनानाम् एको बहूनां विदधाति कामान् नित्यानां चेतनानाम् इति बहुवचनप्रयोगः अनेकत्वमपि आगतं नित्यानाम् इत्युक्तत्वात् नित्यत्वमपि अस्ति अतः नित्यत्वमपि आगतं बहु चेतनत्वमपि आगतम् इत्यर्थः बहुत्वमपि आगतम् इत्यर्थः प्रकृतिं पुरुषं चैव विध्यनादि उभावपि केचन वदन्ति खलु चेतनाः नित्याः अनेके न सन्ति इति एकः एव चेतनः एकमेव ब्रह्म इत्येव खलु वदन्ति तदानीं तु तत् न शक्यते परमपुरुषापेक्षया
भिन्नः अयं चेतनः स च चेतनः नानास्वरूपः। प्रकृतिं पुरुषं चैव विध्यनादि उभाव प्रकृतिः एवं च पुरुषः। प्रकृतिः कर्म उभावपि अनादि। प्रकृतिं पुरुषं चैव विध्यनादि उभावपि इति अविभागश्रुतिरपि नामरूपविभागाभावादेव उपलभ्यते। अविभागश्रुतिरपि उपलभ्यते। कुतः नामरूपविभागः नास्ति, नाम्ना रूपेण च परिष्कृतं न भवति, अतः अनादित्वं वर्तते एव इत्यर्थः। अतः सृष्टेः प्राक् कर्म नासीत्, सृष्टेः प्राक् जीवः नासीत् इति वक्तुमेव न शक्यते। प्रागपि आसीत्, मध्येपि वर्तते, अग्रेपि भविष्यति। अतः नामरूपविभागाभावादेव विभागश्रुतिरपि उपपद्यते। अविभागश्रुतिरपि तत्र विरोधाय न भवति। अत्र पाठान्तरं सृष्टेः प्राक् अत्र न कर्मा विभागादि चेत् न अनादित्वाद् उपलभ्यते चाप्युपलभ्यते च इत्यस्ति खलु। तत्र प्राक् कर्म नासीत् इत्युक्तं खलु, तदेव वदति सृष्टेः प्राक् कर्म न विद्यते। कुतः? क्षेत्रज्ञाभावात्। क्षेत्रज्ञ एव नास्ति खलु, अतः कर्म नास्ति इति कर्मणः अपि अविद्यमानत्वं वक्तुम् अयं पक्षे अयं विचारः एतस्मिन् पक्षे। तदभावश्च सदैव सौम्येनमग्र आसीत् इत्यत्र उक्तं, तन्नास्ति इति वक्तुम् इति अवधारणा अवगत विभागात् इति चेत् तन्न अनादित्वात् क्षेत्रज्ञानां तत्तत् कर्म प्रवाहाणां च क्षेत्रज्ञः भवति, अतः तत् कर्मापि भवति। यद् अनादित्वात् क्षेत्रज्ञानां, क्षेत्रज्ञः अपि अनादिः, तत्कर्मापि कर्म प्रवाहः अपि अनादिः। अतः कर्म प्रवाहाणामपि अनादित्वं, क्षेत्रज्ञानामपि अनादित्वम्। तद्धेनं तर्हि अव्याकृतमासीत् तन्नामरूपाभ्यां व्याक्रियता एतदेव प्रमाणमपि। नामरूपाभ्यां व्याक्रियता इति नामरूपव्याकरणमात्रश्रवणात्, नामव्याकरणं रूपव्याकरणम् इत्येतदेव तत्र श्रूयते इत्यर्थः। क्षेत्रज्ञानं स्वरूपानादित्वं सिद्धम्। तद्धि इति व्याक्रियता इति नामरूपव्याकरणमात्रश्रवणात् क्षेत्रज्ञानां स्वरूप अनादित्वं सिद्धम्। नामरूपव्याकरणमात्रश्रवणात्, नामरूपव्याकरणमेव अत्र श्रूयते। एवं चेत् तस्य नाम रूपम् उभयमेव विस्तृतं भवति। तर्हि तद् आसीत् खलु, तत् अस्ति चेत् तत्कृते नाम, तत्कृते व्याकरणरूपम्। अतः नामविस्तारः रूपविस्तारः इत्याकारकः विद्यमानस्यैव भवति। अतः तत् प्रागपि तत् अस्त्येव, अविद्यमानस्य सृष्टिः कथम्? अतः इत्यर्थः। उपपद्यते क्षेत्रज्ञस्वरूपानादित्येपि नामरूपविभागाभावादि, नामरूपविभागात् अविभागाभावात् अविभागश्रुतिः, नामरूपविभाग अभावात् अविभागश्रुतिः। क्षेत्रज्ञस्वरूप अनादित्वेपि, क्षेत्रज्ञं तु स्वरूपेण अनादि विद्यमानमेव तत्, परन्तु तदानीं सदैव इत्यस्ति खलु इति चेत् तस्मात् विभक्तं न भवति खलु। कुतः? नामरूपविभागः नास्ति, अतः अविभक्तरूपेण तस्मिन् भवति तत् इत्यर्थः। अतः विद्यमानमेव तद् भविष्यति इत्यर्थः।
प्रधानपरमाण्वादीनां परिमितशक्तिकत्वात्। पश्यतु, प्रधानमेव जगत्कारणं भवितुमर्हति, परमाणुरेव जगत्कारणं भवितुमर्हति नैयायिकानां दृष्ट्या। परमाणूनां संयोगेनैव जगत् क्रमेण सृष्टं भवति इत्यादिकमपि वक्तुं शक्यते। परन्तु परमाणुर्वा भवेत् प्रधानुर्वा भवेत् तत् जगत्कारणं न भवितुमर्हति, यतोहि तस्मिन् अपरिमितशक्तिर्नास्ति, परिमितशक्तिमत्वमेव अस्ति। परमाणुद्वयं किं कुर्यात्? द्वयोः संयोगं कुर्यात्, द्व्यणुकं त्र्यणुकत्रयाणां संयोगं कुर्यात्, तावदेव खलु करोति। द्व्यणुकत्रयाणां संयोगं कृत्वा त्र्यणुकस्य उपजनिर्भवति। अतः एतत् सर्वमपि सीमितशक्तिकम्, एतावदेव। परं ब्रह्मतत्त्वं यद्वर्तते तत्कृते तु असीमितं सामर्थ्यं वर्तते। अतः ब्रह्मणि उपपत्तेश्च प्रधानपरमाण्वादीनां परिमितशक्तिकत्वात् लोकदृष्टवस्तु सजातीयत्वाच्च। तदग्रिमं सूत्रम् उपलभ्यते च श्रुतिस्मृतयोः क्षेत्रज्ञानामनादित्वं ज्ञाव्यं। हाँ, उपपद्यते च क्षेत्रज्ञस्वरूप अनादित्वेपि नामरूप विभागाभावात् अविभागश्रुतिः। अनादित्वेपि तस् अनादिरपि नामरूप विभागो नास्ति, अतः अविभाक्तरूपेण तत् भवति, एकमेव भवति इत्यर्थः। विभक्तं भवति चेत् द्वयं, विभक्तमेव न भवति तेन सहैव भवति, ऐक्यभावं प्राप्य भवति। यदा नामरूप विभागः भवति तदानीं भेदः आयाति। अन्यथा अकृत अभ्यागम कृत विप्रणाश प्रसंग तदेव। अन्यथा सृष्टौ अकृतस्यापि आगमनम् अभूत्, कृतस्यापि नाशः अभूत् इति स्यात्। नाम समानरूपेण सृष्टिं करोति चेत् तादृशी क्षतिर्भवति इत्यर्थः। उपलभ्यते च श्रुतिस्मृत्योः क्षेत्रज्ञानाम् अनादित्वम्। श्रुतिस्मृत्योः क्षेत्रज्ञानाम् अनादित्वम् उपलभ्यते ज्ञाज्ञौ द्वावजौ विशेषौ नित्यानित्यानां चेतनश्चेतनानां प्रकृतिं पुरुषं च विद्यनादि उभावपि। तत् पूर्वमेव उक्तं। न जायते म्रियते वा विपश्चित् नायं कुतश्चित् न बभूव कश्चित् अजः नित्यः शाश्वतः अयं पुराणः इत्येव खलु वदति श्रुतिः स्मृतिरपि। सर्वधर्मोपपत्तेश्च प्रधानपरमाण्वादिषु अनुपपन्नानां स्वपक्षदोषात् इत्यादिषु उक्तानां च सर्वेषां धर्माणां कारणत्वोपपादकानां ब्रह्मणि उपपत्तेश्च ब्रह्मैव कारणम्। उपपत्तेः ब्रह्मकारणम्। किम् उपपत्तेः? ब्रह्मणि उपपत्तेः ब्रह्मकारणम् इत्यर्थः। किम् उपपद्यते? परमपुरुषः। नाम नदी सरी नद्यादिकं सागरादिकमपि स्रष्टुमर्हति। तावत् किम् यत् सृष्टमेव न भवति नित्यम् इत्येवं रूपेण वदन्तः भवामः वयं लोके नैयायिकप्रभृतिवत् आकाशादिकं तस्यापि सर्जनं सः करोति। अतः एव आत्मना आकाशः सम्भूतः इत्युक्तम्। अतः तत्तादृशं सामर्थ्यम् अपरिमितशक्तिमति परमपुरुषे एव सम्भवति। अतः परिमितशक्तिमत् यत् प्रधानं तत् जगत्कारणम् इति न वक्तव्यम्। परिमितशक्तिमत् यत् परमाण्वादिकं तत् जगत्कारणम् इति न वक्तव्यम्। तत्रापि कारणत्वं समवायिकारणत्वेन रूपेण उच्यते चेदपि उपपादयन्ति। समवायिकारणत्वं नाम उपादानकारणत्वम् एवं निमित्तकारणत्वम् उभयमपि परमपुरुषे एव। परं ब्रह्मैव अभिन्ननिमित्तोपादानं कारणम्। तद्विना अन्यत् किमपि न भवितुमर्हति। यतोहि अन्यत्र सर्वत्रापि परिमितशक्तिमत्वमेव अपरिमितशक्तिमत्वं नास्ति। न कथमपि सम्भवितुमपि अर्हति इत्यर्थः। अतः
परिमितशक्तिकानां एतेषां कारणत्वमेव कथमपि न सम्भवति इत्यर्थः। ब्रह्मणः शास्त्रैकसमधिगम्यतया सकलेतरविसजातीयत्वेन अचिन्तशक्तित्वात् इदं परं ब्रह्म तु शास्त्रैकसमधिगम्यं तत्कृते अन्यत् किमपि प्रमाणमपि नास्ति। एवञ्च सकल इतरविसजातीयं मत्तः अपि भिन्नं यज्जगतीतले अचेतनं सहस्रं वर्तते तेभ्यः सर्वेभ्यः अपि सर्वथा भिन्नं चेतनाचेतनेभ्यः सर्वेभ्यः सर्वथा विसजातीयं सजातीयं न विरुद्धम् इत्यर्थः भिन्नम् इत्यर्थः। अतः तत् परं ब्रह्म अचिन्त्यशक्तिकम्। अतः सर्वशक्तित्वश्रुतेः सर्वम् उपपन्नं सर्वशक्तित्वश्रुतिः तत्र अस्ति। अतः तत्कृते सर्वम् उपपद्यते तस्मात् सर्वं सृष्टमपि भवितुमर्हति इत्यर्थः। अन्यस्मात् न भवितुमर्हति। सर्वशक्तित्वश्रुतेः सर्वम् उपपन्नम् इत्यर्थः इति प्रयोजनवत्वाधिकरणम् इति श्रीभगवद्रामानुजविरचिते वेदान्तदीपे द्वितीयाध्यायस्य प्रथमः पादः इति स्मृतिपादः। लोकवत्तुलीलाकैवल्यं वैषम्यनयैर्घण्येन सापेक्षत्वात् तथा हि दर्शयति न कर्मा विभागादिचेन्नानादित्वादुपपद्यते चाप्युपलभ्यते च सर्वधर्मोपपत्तेश्च। श्रीमते रामानुजाय नमः। पाते